श्रीमहागणपत्येकविंशतिनामस्तोत्रम्। ॐ गणञ्जयो गणपतिर्हेरम्बोधरणीधरः महागणपतिर्लक्षप्रदः क्षिप्रप्रसादनः अमोघसिद्धिरमितो मन्त्रश्चिन्तामणिर्निधिः सुमङ्गलो बीजमाशा पूरको वरदः शिवः। काश्यपो नन्दनो वाचा सिद्धो ढुण्डिर्विनायकः मोदकैरेभिरत्रैकविंशत्या नामभिः पुमान्। यः स्तौति मद्गतमना ममाराधनतत्परः स्तुतो नाम्नां सहस्रेण तेनाहं नात्र संशयः। नमो नमः सुरवरपूजिताङ्घ्ये नमो नमो निरूपममङ्गलात्मने नमो नमो विपुलकरैकसिद्धये नमो नमः कैकलमाननायते। किङ्किणिगणरणिस्तव तव चरणः प्रकटितगुरुमिति चारित्रगणः मदजललहरी कलितकपोलः शमयतु दुरितं गणपतिनृपणाम्। इति श्रीगणपत्येकविंशतिनामस्तोत्रं सम्पूर्णम्।